देय्यम् अववर्णीन क्षत्रे मेषराजो जातां चेतुलक्ष्मीनाम्नीम् अस्य इमां दम्पतीम् आपदो नाचेन धियां सम्पदो वर्धेव धियां अभिवृद्धिं प्रेत्य अनुकूलं प्रेत्य सर्वतत्त्वनाचेन धियां प्रवृत्तिविजये विद्याविजये उन्नतश्रेणीभाव्यर्थम् अस्य यजमानस्य कार्य अभ्यासस्थापने महालक्ष्म्याः नित्यनिवासत्यर्थम् महागणपति कृपाकटाक्षसिद्ध्यर्थम् उपरीश्वरश्रेयोभिवृद्ध्यर्थम् ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरवरद सर्वजन्मे विषमाय स्वाहा महागणपति नमः ओम गणानां स्वाहा गणपतिं नमामहे कविं कवीनामवत्रवत्तमं ईश्वरा चन्द्रमणाब्रह्मणस्पदा आनन्दन्मन् मुदिवित्ति दसादनम् ओम श्री महागणपतये नमः ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् ओम भूर्भुवस्सुवः स्वाति नक्षत्रे तुलाराजौ जातं रामो आनन्दनाम देय्यम् अपवर्णी नक्षत्रे मेषराजौ जातां केतुलक्ष्मीनाम्नीम् इमां दम्पतीम् आपदो नाचेन धियां सम्पदो वर्धेव अभिवृद्धिं प्रेत्य अनुकूलं प्रेत्य सर्वशत्रुन्नाचेन धियां प्रवृत्तिविषये विद्याविषये उन्नतश्रेणीप्राप्त्यर्थं महागणपति कृपाकटाक्षसिद्ध्यर्थम् अस्य यजमानस्य स्थापने कायिकाभ्यासस्थापने महालक्ष्म्याः नित्यनिवाससिद्ध्यर्थं सर्वैक्यसिद्ध्यर्थम् उपरीश्वरश्रेयोभिवृद्ध्यर्थं सर्व ऐक्यमसिद्ध्यर्थम् ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरवरदसजमितमनये स्वाहा महागणपति नमः ओम गणानां स्वाहा गणपतिं नमामहे कविं कवीनामवत्रवत्तमं ज्येष्ठराजं ब्रह्मणस्पदा आनन्दन्मन् मुदिवित्ति दसादनम् ओम श्री महागणपतये नमः ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् ओम भूर्भुवस्सुवः स्वाति नक्षत्रे तुलाराजौ जातं रामो आनन्दनाम देय्यम् अववर्णी नक्षत्रे मेषराजौ जातां केतुलक्ष्मीनाम्नीम् इमां दम्पतीम् आपदो नाचेन धियां सम्पदो वर्धेव अभिवृद्धिं प्रेत्य अनुकूलं प्रेत्य सर्वशत्रुन्नाचेन धियां प्रवृत्तिविजये विद्याविजये उन्नतश्रेणीभाव्यर्थम् अस्य यजमानस्य कायिकाभ्यासस्थापने महालक्ष्म्याः नित्यनिवाससिद्ध्यर्थं महागणपति कृपाकटाक्षसिद्ध्यर्थं सर्व ऐक्यमत्यसिद्ध्यर्थं सर्व ईश्वरसिद्ध्यर्थम् ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरवरदसजमितमनये स्वाहा महागणपति नमः ओम गणानां स्वाहा गणपतिं नमामहे कविं कवीनामवत्रवत्तमं ज्येष्ठराजं ब्रह्मणस्पदा आनन्दन्मन् मुदिवित्ति दसादनम् ओम श्री महागणपतये नमः ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् ओम भूर्भुवस्सुवः स्वाति नक्षत्रे तुलाराजौ जातं रामो आनन्दनाम देय्यम् अपवर्णी नक्षत्रे मेषराजौ जातां केतुलक्ष्मीनाम्नीम् इमां यजमानस्य कुटुम्बिनीं सककुटुम्बम् आपदो नाचेन धियां सम्पदो वर्धेव अभिवृद्धिं प्रेत्य अनुकूलं प्रेत्य सर्वशत्रुन्नाचेन धियां अस्य यजमानस्य कायिकाभ्यासस्थापने महालक्ष्म्याः नित्यनिवाससिद्ध्यर्थं सर्वैश्वर्यसिद्ध्यर्थं महागणपति कृपाकटाक्षसिद्ध्यर्थं सर्व ऐक्यमसिद्ध्यर्थम् उपरीश्वरश्रेयोभिवृद्ध्यर्थम् ओम ह्रीं क्लीं ग्लौं गणपतये वरवरद